श्रीदुर्गा सप्तशती चतुर्थोऽध्यायः। ध्यानम्। ॐ कालाभ्राभां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखाम्। ॐ कालाभ्राभां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखाम्। शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्रां। शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्रां। सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं। सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं। ध्यायेद्दुर्गां जयाख्यां त्रिदशपरिवृतां सेवितां सिद्धिकामैः। ध्यायेद्दुर्गां जयाख्यां त्रिदशपरिवृतां सेवितां सिद्धिकामैः। ॐ नमः चण्डिकायै। ॐ नमः चण्डिकायै। ॐ ऋषिरुवाच। ॐ ऋषिरुवाच। शक्रादयः सुरगणा निहतेति वीर्ये। शक्रादयः सुरगणा निहतेति वीर्ये। तस्मिन् दुरात्मनि सुरारिबले च देव्या। तस्मिन् दुरात्मनि सुरारिबले च देव्या। तां तुष्टुवुः प्रणतिनम्रशिरोधरांसा। तां तुष्टुवुः प्रणतिनम्रशिरोधरांसा। वाग्भिः प्रहर्षपुलकोद्दग्मचारुदेहा। वाग्भिः प्रहर्षपुलकोद्दग्मचारुदेहा। देव्या यया ततमिदं जगदात्मशक्त्या। देव्या यया ततमिदं जगदात्मशक्त्या। निःशेषदेवगणशक्तिसमूहमूर्त्या। निःशेषदेवगणशक्तिसमूहमूर्त्या। तामम्बिकामखिलदेवमहर्षिपूज्या। तामम्बिकामखिलदेवमहर्षिपूज्या। भक्त्या नताः स्म विदधातु शुभानिशानः। भक्त्या नताः स्म विदधातु शुभानिशानः। यस्याः प्रभावमतुलं भगवानन्तो। यस्याः प्रभावमतुलं भगवानन्तो। ब्रह्मा हरश्च न हि वक्तुमलं बलं च। ब्रह्मा हरश्च न हि वक्तुमलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय। सा चण्डिकाखिलजगत्परिपालनाय। नाशाय चाशुभभयस्य मतिं करोतु। नाशाय चाशुभभयस्य मतिं करोतु। या श्रीः स्वयं सुकृतिनां भवनेष्वलक्ष्मी। या श्री स्वयं सुकृतिनां भवनेष्वलक्ष्मी। पापात्मनां कृतधियां हृदयेषु बुद्धिः। पापात्मनां कृतधियां हृदयेषु बुद्धिः। श्रद्धा सतां कुलजनप्रभवस्य लज्जा। श्रद्धा सतां कुलजनप्रभवस्य लज्जा। तां त्वां नताः स्म परिपालय देवि विश्वम्। तां त्वां नताः स्म परिपालय देवि विश्वम्। किं वर्णयाम तव रूपमचिन्त्यमेतत्। किं वर्णयाम तव रूपमचिन्त्यमेतत्। किं चातिवीर्यमसुरक्षयकारि भूरि। किं चातिवीर्यमसुरक्षयकारि भूरि। किं चाहवे सुचरितानि तवाद्भुतानि। किं चाहवेषु चरितानि तवाद्भुतानि। सर्वेषु देव्यसुरदेवगणाधिकेषु। सर्वेषु देव्यसुरदेवगणाधिकेषु। हेतुः समस्तजगतां त्रिगुणापि दोषैः। हेतुः समस्तजगतां त्रिगुणापि दोषैर्न न ज्ञायसे हरिहरादिरनन्तैः।
हरिहरादिभिरप्यपारा ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूतं सर्वाश्रयाखिलमिदं जगदंशभूतम् अव्याकृता हि परमा प्रकृतिस्त्वमाद्या अव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्याः समस्तसुरता समुदीरणेन यस्याः समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी तृप्तिं प्रयाति सकलेषु मुखेषु देवी स्वाहा शिवै पितृगणस्य च तृप्तहेतु स्वाहा शिवै पितृगणस्य च तृप्तिहेतु रुच्यार्यस्ते स्वमत एव जनैः स्वधा च उच्चार्यसे त्वमत एव जनैः स्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रता त्वम् या मुक्तिहेतुरविचिन्त्य महाव्रता त्वम् अभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः अभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः मोक्षार्थिभिरमुनिभिरस्तसमस्तदोषैः मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैः विद्यासि सा भगवती परमा हि देवी विद्यासि सा भगवती परमा हि देवी शब्दात्मिका सुविमलर्यगुषां निधानम् शब्दात्मिका सविमलङ्गजुषां निधानम् उद्गीतरम्यपदपाठवतां च साम्नाम् उद्गीतरम्यपदपाठवतां च साम्नाम् देवी त्रयी भगवती भवभावनाय देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्त्री वार्ता च सर्वजगतां परमार्तिहन्त्री मेधासि देवी विदिताखिलशास्त्रसारा मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौरसङ्गा दुर्गासि दुर्गभवसागरनौरसङ्गा श्रीः कैटभारिहृदयैककृताधिवासा श्रीकेटभारिहृदयैककृताधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईषत्सहासममलं परिपूर्णचन्द्र ईषत्सहासममलं परिपूर्णचन्द्र बिम्बानुकारिकनकोत्तमकान्तिकान्तम् बिम्बानुकारिकनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहृतमात्तरुषा तथापि अत्यद्भुतं प्रहृतमात्तरुषा तथापि वक्त्रं विलोक्यमसहसा महिषासुरेण वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवि कुपितं भ्रकुटीकरालम् दृष्ट्वा तु देवि कुपितं भ्रुकुटीकरालम् उद्यच्च शाङ्कः सदृशच्च वियन्न सद्यः उद्यच्च साङ्गसदृशच्च वियन्य सद्यः प्राणान्मुमोच महिषस्तदतीव चित्रम् प्राणान्मुमोच महिषस्तदतीव चित्रम् कैर्जीव्यते हि कुपितान्तकदर्शनेन यजीव्यते हि कुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि सद्यो विनाशयसि कोपवती कुलानि विज्ञातमेतदधुनैव यदस्तमेतन् विज्ञातमेतदधुनैव यदस्तमेतन्
नीतं बलं सुविपुलं महिषासुरस्य नीतं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदे सुधनानि तेषां मता जनपदे सुधनानि तेषां यशांसि न च सीदति धर्मवर्गः तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्त एव निर्भीतात्मजभृत्यदारा धन्यास्त एव निर्भीतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना येषां सदाभ्युदयदा भवति प्रसन्ना धर्म्याणि देवि सकलानि सदैव कर्मा कर्माणि देव सकलानि सदैव कर्मा नित्यादृतः प्रतिदिनं सुकृती करोति नित्यादृतः प्रतिदिनं सुकृति करोति स्वर्गं प्रयाति च ततो भवति प्रसादा स्वर्गं प्रयाति च ततो भवति प्रसादात् लोकत्रयेऽपि फलदा ननु देवि तेन लोकत्रये विफलदाननुदेवि तेन दुर्गे स्मृता हरसि भीतिमशेषजन्तो दुर्गे स्मृता हरसि भीतिमशेषजन्तो स्वस्थैः स्मृता मतिमतीव शुभां ददासि स्वस्थै स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणिका त्वदन्या दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता सर्वोपकारकरणाय सदार्द्रचित्ता तेभिर्हतैर्जगदुपैति सुखं तथैते तेभिर्हते जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापम् कुर्वन्तु नाम नरकाय चिराय पापम् सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवी मत्वेति नूनमहितान् विनिहंसि देवी दृष्ट्वैव किं न भवति प्रकरोति भस्म दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरा नरिषु यत् प्रहिणोषि शस्त्रम् सर्वासुरा नरिषु यत्र हिरोहि शस्त्रम् लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता लोकान् प्रयान्तु रिपवो हि शस्त्रपूता इत्थं मतिर्भवति ते स्वपितेति साध्वी इत्थं मतिर्भवति ते स्वपितेति साध्वी खड्गप्रभानिकरविस्फुरणैस्तथोग्रैः खड्गप्रभानिकरविस्फुरणैस्तथोग्रे शूलाग्रकान्तिस्निवहेन दृशोऽसुराणां शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् यन्नागता विलयमन्सुमदिन्दुखण्ड यन्नागता विलयमन्सुमदिन्दुखण्ड योग्याननं तव विलोकयतां तदेतत् योग्याननं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देवि शीलं दुर्वृत्त्यवृत्तशमनं तव देवि शीलम् रूपं तथैतदविचिन्त्यमतुल्यमन्यै रूपं तथैतदविचिन्त्यमतुल्यमन्ये वीर्यं च हन्त्रि हृतदेव पराक्रमाणां वीर्यं च हन्त्रि हृतदेव पराक्रमाणां वैरिष्वपि प्रकटितैव दया त्वयेत्थं वैरिष्वपि प्रकटयैव दया त्वयेत्थम् केनो
त्वय्येनोपमा भवतु तेस्य पराक्रमस्य त्वय्येनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारिपुत्र रूपं च शत्रुभयकार्यतिहारिपुत्र चित्ते कृपा समरनिष्ठुरता च दृष्ट्वा चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रैलोक्यमेतदखिलं निपुनाशनेन त्रातं त्वया समरमूर्धनितेऽपि हत्वा त्रातं त्वया समरमूर्धनितेऽपि हत्वा नीता दिवं रिपुगणा भयमप्यपास्त नीतादिवं रिपुगणा भयमप्यपास्त मस्माकमुन्मदसुरारिभवं नमस्ते अस्माकमुन्मदसुरारिभवं नमस्ते शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्यानिः स्वनेन च घण्टास्वनेन नः पाहि चापज्यानि स्वनेन च प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि तैरक्षांस्मास्तथा भुवम् यानि चात्यर्थघोराणि ते अस्मास्तथा भुवम् खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः करवल्लभसङ्गीनि तैरस्मान् रक्ष सर्वतः ऋषिरुवाच ऋषिरुवाच एवम् अस्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः एवं सुदासुरैर्देवैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता भक्त्या समस्तैर्दिव्यैः धूपैस्तु धूपिता प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान् प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान् देव्य उवाच देव्युवाच व्रियतां त्रिदशाः सर्वे यदस्मत्तोऽभिवाञ्छितम् वीरतां सर्वे यस्मत्तोऽभिवाञ्छितम् देवा ऊचुः देवाऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयं निहतः शत्रुरसमाकं महिषासुरः यदयं नियतं शत्रुरस्माकं महिषासुरः यदि चापि वरो देयस्त्वयास्माकं महेश्वरी यदि चापि वरोदेयस्त्वयास्माकं महेश्वरी संस्मृता संस्मृता त्वं नो हिंसेथाः परमापदः संस्मृता तं नो हिंसेथा परमापदः यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने तस्य वित्तर्धिविभवैर्धनदारादिसम्पदा वृद्धये स्नत्र सन्ना त्वं भवेथाः सर्वदाम्बिके ऋषिरुवाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप इत्ते
इत्येतत्कथितं भूप सम्भूता सा यथा पुरा इत्येतत्कथितं भूप सम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी पुनश्च गौरी देहात् सा समुद्भूता यथाभवत् पुनश्च गौरी देहात् सा समुद्भूता यथाभवत् वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयो वधाय शुम्भदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानामुपकारिणी रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते ह्रीं ॐ श्रीमार्कण्डेयपुराणे सावर्णिके मनवन्तरे देवी माहात्म्ये सक्रादिस्तुतिर्नाम चतुर्थोऽध्यायः। श्रीजगदम्बार्पणमस्तु।